श्री लक्ष्मी नृसिंहाष्टोत्तर शतनाम स्तोत्र विनियोगः। ओम अस्य श्री लक्ष्मी नृसिंहाष्टोत्तर शतदिव्यनाम स्तोत्र मंत्रस्य श्री नारायण ऋषिः श्री नृसिंहो देवता अनुष्टुप् छन्दः श्री नृसिंह प्रसाद सिद्ध्यर्थे जपे विनियोगः। ओम श्री नृसिंहः पुष्कराक्षः कराल विकृताननः हिरण्यकशिपोर्वक्षो विदारण नखांकुशः प्रह्लाद वरदः श्रीमान् न प्रमेय पराक्रमः अभक्त जन संहारी भक्तानाम भयप्रदः ज्वालामुखस्तीक्ष्ण केश तीक्ष्ण दष्ट्रो भयंकरः उत्तप्त हेम संकाश सटाधूत बलाहकः त्रिनेत्र कपिलः प्रांशु सोम सूर्याग्निलोचनः स्थूलग्रीवः प्रसन्नात्मा जाम्बूनद परिधृतः व्योमकेशः प्रभृतिभिः त्रिदेवेशैरविष्टुतः उपसंहृत सप्तार्चिः कवलीकृतमारुतः दिग्गजावलिदर्पघ्नः कद्रोज विषनाशनः अभिचारक्रियाहन्ता ब्रह्मण्यो भक्तवत्सलः समुद्रसलिलतात्राता हलाहल विशीर्णकृत ओजः प्रपूरिताशेष चलाचल जगत्त्रयः ऋषिकेशो जगत्त्राणः सर्वगः सर्वकामदः नास्तिक प्रत्ययथार्थाय दर्शितात्मा प्रभाववान् हिरण्यकशिरोपग्रे सभास्तंभ समुद्भवः उग्राग्निज्वालमाली च श्रुतीक्ष्णो भीमदर्शनः दग्धाखिल जगज्जन्तु कारणं जगतामपि आधारः सर्वभूतानां ईश्वरः सर्वटाटकः विष्णुर्जिष्णुर्जगतधाम बहिरन्तः प्रकाशकः योगिहृत् पद्म मध्यस्थो योगो योगविदुत्तमः स्रष्टा हरता जगत्त्राता व्योमरूपी जनार्दनः चिन्मयः प्रकृतिः साक्षी गुणातीतो गुणाश्रयः मखविच्छेदकृत्कर्ता सर्वपाशविदारकः व्यक्ताव्यक्तः स्वरूपो यः सूक्ष्म सदसदात्मकः अव्ययः शाश्वतोऽनन्तो वीरजित परमेश्वरः मायावी मरुदाधारो निमिषोक्षर एव च अनादिनिधनो नित्यः प्रब्रह्माभिदायकः शङ्खचक्रगदाशार्ङ्ग प्रकाशित चतुर्भुजः पीताम्बरधरः स्रग्वी कौस्तुभाभरणोज्ज्वलः श्रियाद्भासित वामाङ्ग श्रीवत्सेन विराजितः प्रसन्नवदनः शान्तो लक्ष्मीप्रिय परिग्रहः वासुदेवो महादेवो वाक्यपुष्पप्रभूचितः उद्युक्ताहवहुङ्कार भीषिताखिल दिङ्मुखः गर्जन्वीरासनासीनः कठोरकुटिलेक्षणः दैतेयक्षतवोक्षस्त्री गार्द्रीकृतनखायुधः अशेषप्राणिभयदः प्रचण्डो दण्डताण्डवः निटिलस्त्रितकरमाम्बु सम्भूतज्ज्वलितताननः वज्रसिंहो महमूर्ति भीमो भीमपराक्रमः स्वभक्तार्पितकारुण्यो बहुक्तो बहुरूपधृक् एवम् अष्टोत्तरशतं नाम्ना नरसिंहरूपिणः नरकेसरिणा दत्तं स्वप्ने शेषाय धीमते आयुरारोग्य संपत्तिः पुत्रपौत्र प्रवर्धन। ओम श्री नृसिंहः पुष्कराक्षः कराल विकृताननः हिरण्यकशिपोर्वक्षो विदारण नखांकुशः प्रह्लाद वरदः श्रीमान् न प्रमेय पराक्रमः अभक्त जन संहारी भक्तानाम भयप्रदः ज्वालामुखस्तीक्ष्ण केश तीक्ष्ण दष्ट्रो भयंकरः उत्तप्त हेम संकाश सटाधूत बलाहकः त्रिनेत्र कपिलः प्रांशु सोम सूर्याग्निलोचनः स्थूलग्रीवः प्रसन्नात्मा जाम्बूनद
परिधृतः व्योमकेशः प्रभृतिभिस्त्रिदेवेशैरविष्टुतः उपसंहृत सप्तार्चिः कवलीकृतमारुतः दिग्गजावलिदर्पघ्नः कद्रोजविषनाशनः अभिचारक्रियाहन्ता ब्रह्मण्यो भक्तवत्सलः समुद्रसलिलतात्राता हलाहलविशीर्णकृत ओजः प्रपूरिताशेष चलाचल जगत्त्रयः ऋषिकेशो जगत्त्राणः सर्वगः सर्वकामदः नास्तिक प्रत्ययथार्थाय दर्शितात्मा प्रभाववान् हिरण्यकशिरोपग्रे सभास्तंभ समुद्भवः उग्राग्निज्वालमाली च श्रुतीक्ष्णो भीमदर्शनः दग्धाखिल जगज्जन्तु कारणं जगतामपि आधारः सर्वभूतानां ईश्वरः सर्वटाटकः विष्णुर्जिष्णुर्जगतधाम बहिरन्तः प्रकाशकः योगिहृत्पद्ममध्यस्थो योगो योगविदुत्तमः स्रष्टा हरता जगत्त्राता व्योमरूपी जनार्दनः चिन्मयः प्रकृतिः साक्षी गुणातीतो गुणाश्रयः मखविच्छेदकृत्कर्ता सर्वपाशविदारकः व्यक्ताव्यक्तः स्वरूपो यः सूक्ष्म सदसदात्मकः अव्ययः शाश्वतोऽनन्तो वीरजित् परमेश्वरः मायावी मरुदाधारो निमिषोऽक्षर एव च अनादिनिधनो नित्यः प्रब्रह्माभिदायकः शङ्खचक्रगदाशार्ङ्ग प्रकाशित चतुर्भुजः पीताम्बरधरः स्रग्वी कौस्तुभाभरणोज्ज्वलः श्रियाद्भासितवामाङ्ग श्रीवत्सेन विराजितः प्रसन्नवदनः शान्तो लक्ष्मीप्रियपरिग्रहः वासुदेवो महादेवो वाक्यपुष्पप्रभूचितः उद्युक्ताहवहुङ्कार भीषिताखिलदिङ्मुखः गर्जन्वीरासनासीनः कठोरकुटिलेक्षणः दैतेयक्षतवोक्षस्त्री गार्द्रीकृतनखायुधः अशेषप्राणिभयदः प्रचण्डो दण्डताण्डवः निटिलस्त्रितकरमाम्बु सम्भूतज्ज्वलितताननः वज्रसिंहो महमूर्ति भीमो भीमपराक्रमः स्वभक्तार्पितकारुण्यो बहुक्तो बहुरूपधृक् एवं अष्टोत्तरशतं नाम्ना नरसिंहरूपिणः नरकेसरिणा दत्तं स्वप्ने शेषाय धीमते आयुरारोग्यसम्पत्तिः पुत्रपौत्रप्रवर्धन ॐ श्री नरसिंहः पुष्कराक्षः करालविकृताननः हिरण्यकशिपोर्वक्षो विदारणनखाङ्कुशः प्रह्लादवरदः श्रीमान् न प्रमेयपराक्रमः अभक्तजनसंहारी भक्तानामभयप्रदः ज्वालामुखस्तीक्ष्णकेश तीक्ष्णदष्ट्रो भयङ्करः उत्तप्तहेमसङ्काश सटाधूतबलाहकः त्रिनेत्रकपिलः प्रांशु सोमसूर्याग्निलोचनः स्थूलग्रीवः प्रसन्नात्मा जाम्बूनदपरिधृतः व्योमकेशः प्रभृतिभिस्त्रिदेवेशैरविष्टुतः उपसंहृत सप्तार्चिः कवलीकृतमारुतः दिग्गजावलिदर्पघ्नः कद्रोजविषनाशनः अभिचारक्रियाहन्ता ब्रह्मण्यो भक्तवत्सलः समुद्रसलिलतात्राता हलाहलविशीर्णकृत ओजः प्रपूरिताशेष चलाचल जगत्त्रयः ऋषिकेशो जगत्त्राणः सर्वगः सर्वकामदः नास्तिक प्रत्ययथार्थाय दर्शितात्मा प्रभाववान् हिरण्यकशिरोपग्रे सभास्तंभ समुद्भवः उग्राग्निज्वालमाली च श्रुतीक्ष्णो भीमदर्शनः दग्धाखिल जगज्जन्तु कारणं जगतामपि आधारः सर्वभूतानां ईश्वरः सर्वटाटकः विष्णुर्जिष्णुर्जगतधाम
बहिरन्तः प्रकाशकः योगिहृत्पद्ममध्यस्थो योगो योगविदुत्तमः स्रष्टा हरता जगत्त्राता व्योमरूपी जनार्दनः चिन्मयः प्रकृतिः साक्षी गुणातीतो गुणाश्रयः मखविच्छेदकृत्कर्ता सर्वपाशविदारकः व्यक्ताव्यक्तः स्वरूपो यः सूक्ष्म सदसदात्मकः अव्ययः शाश्वतोऽनन्तो वीरजित् परमेश्वरः मायावी मरुदाधारो निमिषोऽक्षर एव च अनादिनिधनो नित्यः प्रब्रह्माभिदायकः शङ्खचक्रगदाशार्ङ्ग प्रकाशित चतुर्भुजः पीताम्बरधरः स्रग्वी कौस्तुभाभरणोज्ज्वलः श्रियाद्भासितवामाङ्ग श्रीवत्सेन विराजितः प्रसन्नवदनः शान्तो लक्ष्मीप्रियपरिग्रहः वासुदेवो महादेवो वाक्यपुष्पप्रभूचितः उद्युक्ताहवहुङ्कार भीषिताखिलदिङ्मुखः गर्जन्वीरासनासीनः कठोरकुटिलेक्षणः दैतेयक्षतवोक्षस्त्री गार्द्रीकृतनखायुधः अशेषप्राणिभयदः प्रचण्डो दण्डताण्डवः निटिलस्त्रितकरमाम्बु सम्भूतज्ज्वलितताननः वज्रसिंहो महमूर्ति भीमो भीमपराक्रमः स्वभक्तार्पितकारुण्यो बहुक्तो बहुरूपधृक् एवम् अष्टोत्तरशतं नाम्ना नरसिंहरूपिणः नरकेसरिणा दत्तं स्वप्ने शेषाय धीमते आयुरारोग्यसम्पत्तिः पुत्रपौत्रप्रवर्धन ॐ श्री नरसिंहः पुष्कराक्षः करालविकृताननः हिरण्यकशिपोर्वक्षो विदारणनखाङ्कुशः प्रह्लादवरदः श्रीमान् न प्रमेयः पराक्रमः अभक्तजनसंहारी भक्तानामभयप्रदः ज्वालामुखस्तीक्ष्णकेश तीक्ष्णदष्ट्रो भयङ्करः उत्तप्तहेमसङ्काश सटाधूतबलाहकः त्रिनेत्रकपिलः प्रांशु सोमसूर्याग्निलोचनः स्थूलग्रीवः प्रसन्नात्मा जाम्बूनदपरिधृतः व्योमकेशः प्रभृतिभिः त्रिदेवेशैरविष्टुतः उपसंहृत्सप्तार्चिः कवलीकृतमारुतः दिग्गजावलिदर्पघ्नः कद्रोजविषनाशनः अभिचारक्रियाहन्ता ब्रह्मण्यो भक्तवत्सलः समुद्रसलिलतात्राता हलाहलविशीर्णकृत ओजः प्रपूरिताशेष चलाचलजगत्त्रयः ऋषिकेशो जगत्त्राणः सर्वगः सर्वकामदः नास्तिकप्रत्ययथार्थाय दर्शितात्मा प्रभाववान् हिरण्यकशिरोपग्रे सभास्तम्भसमुद्भवः उग्राग्निज्वालमाली च श्रुतीक्ष्णो भीमदर्शनः दग्धाखिलजगज्जन्तु कारणं जगतामपि आधारः सर्वभूतानाम् ईश्वरः सर्वटाटकः विष्णुर्जिष्णुर्जगतधाम बहिरन्तः प्रकाशकः योगिहृत्पद्ममध्यस्थो योगो योगविदुत्तमः स्रष्टा हरता जगत्त्राता व्योमरूपी जनार्दनः चिन्मयः प्रकृतिः साक्षी गुणातीतो गुणाश्रयः मखविच्छेदकृत्कर्ता सर्वपाशविदारकः व्यक्ताव्यक्तः स्वरूपो यः सूक्ष्म सदसदात्मकः अव्ययः शाश्वतोऽनन्तो वीरजित् परमेश्वरः मायावी मरुदाधारो निमिषोऽक्षर एव च अनादिनिधनो नित्यः प्रब्रह्माभिदायकः शङ्खचक्रगदाशार्ङ्ग प्रकाशित चतुर्भुजः पीताम्बरधरः स्रग्वी कौस्तुभाभरणोज्ज्वलः श्रियाद्भासितवामाङ्ग श्रीवत्सेन विराजितः प्रसन्नवदनः शान्तो लक्ष्मीप्रियपरिग्रहः वासुदेवो महादेवो वाक्यपुष्पप्रभूचितः उद्युक्ताहवहुङ्कार
भीषिताखिल दिङ्मुखः गर्जन्वीरासनासीनः कठोरकुटिलेक्षणः दैतेयक्षतवोक्षस्त्री गार्द्रीकृतनखायुधः अशेषप्राणिभयदः प्रचण्डो दण्डताण्डवः निटिलस्त्रितकरमाम्बु सम्भूतज्ज्वलितताननः वज्रसिंहो महमूर्ति भीमो भीमपराक्रमः स्वभक्तार्पितकारुण्यो बहुक्तो बहुरूपधृक् एवम् अष्टोत्तरशतं नाम्ना नरसिंहरूपिणः नरकेसरिणा दत्तं स्वप्ने शेषाय धीमते आयुरारोग्यसम्पत्तिः पुत्रपौत्रप्रवर्धन। ॐ श्री नरसिंहः पुष्कराक्षः करालविकृताननः हिरण्यकशिपोर्वक्षो विदारणनखाङ्कुशः प्रह्लादवरदः श्रीमान् न प्रमेयः पराक्रमः अभक्तजनसंहारी भक्तानामभयप्रदः ज्वालामुखस्तीक्ष्णकेश तीक्ष्णदष्ट्रो भयङ्करः उत्तप्तहेमसङ्काश सटाधूतबलाहकः त्रिनेत्रकपिलः प्रांशु सोमसूर्याग्निलोचनः स्थूलग्रीवः प्रसन्नात्मा जाम्बूनदपरिधृतः व्योमकेशः प्रभृतिभिस्त्रिदेवेशैरविष्टुतः उपसंहृत्सप्तार्चिः कवलीकृतमारुतः दिग्गजावलिदर्पघ्नः कद्रोजविषनाशनः अभिचारक्रियाहन्ता ब्रह्मण्यो भक्तवत्सलः समुद्रसलिलतात्राता हलाहलविशीर्णकृत ओजः प्रपूरिताशेष चलाचलजगत्त्रयः ऋषिकेशो जगत्त्राणः सर्वगः सर्वकामदः नास्तिकप्रत्ययथार्थाय दर्शितात्मा प्रभाववान् हिरण्यकशिरोपग्रे सभास्तम्भसमुद्भवः उग्राग्निज्वालमाली च श्रुतीक्ष्णो भीमदर्शनः दग्धाखिलजगज्जन्तु कारणं जगतामपि आधारः सर्वभूतानाम् ईश्वरः सर्वटाटकः विष्णुर्जिष्णुर्जगतधाम बहिरन्तः प्रकाशकः योगिहृत्पद्ममध्यस्थो योगो योगविदुत्तमः स्रष्टा हरता जगत्त्राता व्योमरूपी जनार्दनः चिन्मयः प्रकृतिः साक्षी गुणातीतो गुणाश्रयः मखविच्छेदकृत्कर्ता सर्वपाशविदारकः व्यक्ताव्यक्तः स्वरूपो यः सूक्ष्म सदसदात्मकः अव्ययः शाश्वतोऽनन्तो वीरजित्परमेश्वरः मायावी मरुदाधारो निमिषोऽक्षर एव च अनादिनिधनो नित्यः प्रब्रह्माभिदायकः शङ्खचक्रगदाशार्ङ्ग प्रकाशित चतुर्भुजः पीताम्बरधरः स्रग्वी कौस्तुभाभरणोज्ज्वलः श्रियाद्भासितवामाङ्ग श्रीवत्सेन विराजितः प्रसन्नवदनः शान्तो लक्ष्मीप्रियपरिग्रहः वासुदेवो महादेवो वाक्यपुष्पप्रभूचितः उद्युक्ताहवहुङ्कार भीषिताखिलदिङ्मुखः गर्जन्वीरासनासीनः कठोरकुटिलेक्षणः दैतेयक्षतवोक्षस्त्री गार्द्रीकृतनखायुधः अशेषप्राणिभयदः प्रचण्डो दण्डताण्डवः निटिलस्त्रितकरमाम्बु सम्भूतज्ज्वलितताननः वज्रसिंहो महमूर्ति भीमो भीमपराक्रमः स्वभक्तार्पितकारुण्यो बहुक्तो बहुरूपधृक् एवम् अष्टोत्तरशतं नाम्ना नरसिंहरूपिणः नरकेसरिणा दत्तं स्वप्ने शेषाय धीमते आयुरारोग्यसम्पत्तिः पुत्रपौत्रप्रवर्धन। ॐ श्री नरसिंहः पुष्कराक्षः करालविकृताननः हिरण्यकशिपोर्वक्षो विदारणनखाङ्कुशः प्रह्लादवरदः श्रीमान् न प्रमेयः पराक्रमः अभक्तजनसंहारी भक्तानामभयप्रदः
ज्वालामुखस्तीक्ष्णकेश तीक्ष्णदष्ट्रो भयङ्करः उत्तप्त हेम संकाश सटाधूतबलाहकः त्रिनेत्र कपिलः प्रांशु सोमसूर्याग्निलोचनः स्थूलग्रीवः प्रसन्नात्मा जाम्बूनद परिधृतः व्योमकेशः प्रभृतिभिः त्रिदेवेशैरविष्टुतः उपसंहृत सप्तार्चिः कवलीकृतमारुतः दिग्गजावलिदर्पघ्नः कद्रोजविषनाशनः अभिचारक्रियाहन्ता ब्रह्मण्यो भक्तवत्सलः समुद्रसलिलतात्राता हलाहलविशीर्णकृत ओजः प्रपूरिताशेष चलाचल जगत्त्रयः ऋषिकेशो जगत्त्राणः सर्वगः सर्वकामदः नास्तिक प्रत्ययथार्थाय दर्शितात्मा प्रभाववान् हिरण्यकशिरोपग्रे सभास्तंभ समुद्भवः उग्राग्निज्वालमाली च श्रुतीक्ष्णो भीमदर्शनः दग्धाखिल जगज्जन्तु कारणं जगतामपि आधारः सर्वभूतानां ईश्वरः सर्वटाटकः विष्णुर्जिष्णुर्जगतधाम बहिरन्तः प्रकाशकः योगिहृत्पद्ममध्यस्थो योगो योगविदुत्तमः स्रष्टा हरता जगत्त्राता व्योमरूपी जनार्दनः चिन्मयः प्रकृतिः साक्षी गुणातीतो गुणाश्रयः मखविच्छेदकृत्कर्ता सर्वपाशविदारकः व्यक्ताव्यक्तः स्वरूपो यः सूक्ष्म सदसदात्मकः अव्ययः शाश्वतोऽनन्तो वीरजित् परमेश्वरः मायावी मरुदाधारो निमिषोऽक्षर एव च अनादिनिधनो नित्यः प्रब्रह्माभिदायकः शङ्खचक्रगदाशार्ङ्ग प्रकाशित चतुर्भुजः पीताम्बरधरः स्रग्वी कौस्तुभाभरणोज्ज्वलः श्रियाद्भासितवामाङ्ग श्रीवत्सेन विराजितः प्रसन्नवदनः शान्तो लक्ष्मीप्रियपरिग्रहः वासुदेवो महादेवो वाक्यपुष्पप्रभूचितः उद्युक्ताहवहुङ्कार भीषिताखिलदिङ्मुखः गर्जन्वीरासनासीनः कठोरकुटिलेक्षणः दैतेयक्षतवोक्षस्त्री गार्द्रीकृतनखायुधः अशेषप्राणिभयदः प्रचण्डो दण्डताण्डवः निटिलस्त्रितकरमाम्बु सम्भूतज्ज्वलितताननः वज्रसिंहो महमूर्ति भीमो भीमपराक्रमः स्वभक्तार्पितकारुण्यो बहुक्तो बहुरूपधृक् एवं अष्टोत्तरशतं नाम्ना नरसिंहरूपिणः नरकेसरिणा दत्तं स्वप्ने शेषाय धीमते आयुरारोग्यसम्पत्तिः पुत्रपौत्रप्रवर्धन ओम श्री नरसिंहः पुष्कराक्षः करालविकृताननः हिरण्यकशिपोर्वक्षो विदारणनखाङ्कुशः प्रह्लादवरदः श्रीमान् न प्रमेयः पराक्रमः अभक्तजनसंहारी भक्तानामभयप्रदः ज्वालामुखस्तीक्ष्णकेश तीक्ष्णदष्ट्रो भयङ्करः उत्तप्त हेम संकाश सटाधूतबलाहकः त्रिनेत्र कपिलः प्रांशु सोमसूर्याग्निलोचनः स्थूलग्रीवः प्रसन्नात्मा जाम्बूनद परिधृतः व्योमकेशः प्रभृतिभिः त्रिदेवेशैरविष्टुतः उपसंहृत सप्तार्चिः कवलीकृतमारुतः दिग्गजावलिदर्पघ्नः कद्रोजविषनाशनः अभिचारक्रियाहन्ता ब्रह्मण्यो भक्तवत्सलः समुद्रसलिलतात्राता हलाहलविशीर्णकृत ओजः प्रपूरिताशेष चलाचल जगत्त्रयः ऋषिकेशो जगत्त्राणः सर्वगः सर्वकामदः नास्तिक प्रत्ययथार्थाय दर्शितात्मा प्रभाववान् हिरण्यकशिरोपग्रे
सभास्तंभ समुद्भवः उग्राग्निज्वालमाली च श्रुतीक्ष्णो भीमदर्शनः दग्धाखिल जगज्जन्तु कारणं जगतामपि आधारः सर्वभूतानां ईश्वरः सर्वटाटकः विष्णुर्जिष्णुर्जगतधाम बहिरन्तः प्रकाशकः योगिहृत्पद्ममध्यस्थो योगो योगविदुत्तमः स्रष्टा हरता जगत्त्राता व्योमरूपी जनार्दनः चिन्मयः प्रकृतिः साक्षी गुणातीतो गुणाश्रयः मखविच्छेदकृत्कर्ता सर्वपाशविदारकः व्यक्ताव्यक्तः स्वरूपो यः सूक्ष्म सदसदात्मकः अव्ययः शाश्वतोऽनन्तो वीरजित् परमेश्वरः मायावी मरुदाधारो निमिषोऽक्षर एव च अनादिनिधनो नित्यः प्रब्रह्माभिदायकः शङ्खचक्रगदाशार्ङ्ग प्रकाशित चतुर्भुजः पीताम्बरधरः स्रग्वी कौस्तुभाभरणोज्ज्वलः श्रियाद्भासितवामाङ्ग श्रीवत्सेन विराजितः प्रसन्नवदनः शान्तो लक्ष्मीप्रियपरिग्रहः वासुदेवो महादेवो वाक्यपुष्पप्रभूचितः उद्युक्ताहवहुङ्कार भीषिताखिलदिङ्मुखः गर्जन्वीरासनासीनः कठोरकुटिलेक्षणः दैतेयक्षतवोक्षस्त्री गार्द्रीकृतनखायुधः अशेषप्राणिभयदः प्रचण्डो दण्डताण्डवः निटिलस्त्रितकरमाम्बु सम्भूतज्ज्वलितताननः वज्रसिंहो महमूर्ति भीमो भीमपराक्रमः स्वभक्तार्पितकारुण्यो बहुक्तो बहुरूपधृक् एवम् अष्टोत्तरशतं नाम्ना नरसिंहरूपिणः नरकेसरिणा दत्तं स्वप्ने शेषाय धीमते आयुरारोग्यसम्पत्तिः पुत्रपौत्रप्रवर्धन ॐ श्री नरसिंहः पुष्कराक्षः करालविकृताननः हिरण्यकशिपोर्वक्षो विदारणनखाङ्कुशः प्रह्लादवरदः श्रीमान् न प्रमेयः पराक्रमः अभक्तजनसंहारी भक्तानामभयप्रदः ज्वालामुखस्तीक्ष्णकेश तीक्ष्णदष्ट्रो भयङ्करः उत्तप्तहेमसङ्काश सटाधूतबलाहकः त्रिनेत्रकपिलः प्रांशु सोमसूर्याग्निलोचनः स्थूलग्रीवः प्रसन्नात्मा जाम्बूनदपरिधृतः व्योमकेशः प्रभृतिभिस्त्रिदेवेशैरविष्टुतः उपसंहृत्सप्तार्चिः कवलीकृतमारुतः दिग्गजावलिदर्पघ्नः कद्रोजविषनाशनः अभिचारक्रियाहन्ता ब्रह्मण्यो भक्तवत्सलः समुद्रसलिलतात्राता हलाहलविशीर्णकृत ओजः प्रपूरिताशेष चलाचलजगत्त्रयः ऋषिकेशो जगत्त्राणः सर्वगः सर्वकामदः नास्तिकप्रत्ययथार्थाय दर्शितात्मा प्रभाववान् हिरण्यकशिरोपग्रे सभास्तंभसमुद्भवः उग्राग्निज्वालमाली च श्रुतीक्ष्णो भीमदर्शनः दग्धाखिल जगज्जन्तु कारणं जगतामपि आधारः सर्वभूतानां ईश्वरः सर्वटाटकः विष्णुर्जिष्णुर्जगतधाम बहिरन्तः प्रकाशकः योगिहृत्पद्ममध्यस्थो योगो योगविदुत्तमः स्रष्टा हरता जगत्त्राता व्योमरूपी जनार्दनः चिन्मयः प्रकृतिः साक्षी गुणातीतो गुणाश्रयः मखविच्छेदकृत्कर्ता सर्वपाशविदारकः व्यक्ताव्यक्तः स्वरूपो यः सूक्ष्म सदसदात्मकः अव्ययः शाश्वतोऽनन्तो वीरजित् परमेश्वरः मायावी मरुदाधारो निमिषोऽक्षर एव च अनादिनिधनो नित्यः प्रब्रह्माभिदायकः शङ्खचक्रगदाशार्ङ्ग प्रकाशित चतुर्भुजः
पीताम्बरधरः स्रग्वी कौस्तुभाभरणोज्ज्वलः श्रियाद्भासितवामाङ्ग श्रीवत्सेन विराजितः प्रसन्नवदनः शान्तो लक्ष्मीप्रियपरिग्रहः वासुदेवो महादेवो वाक्यपुष्पप्रभूचितः उद्युक्ताहवहुङ्कार भीषिताखिलदिङ्मुखः गर्जन्वीरासनासीनः कठोरकुटिलेक्षणः दैतेयक्षतवोक्षस्त्री गार्द्रीकृतनखायुधः अशेषप्राणिभयदः प्रचण्डो दण्डताण्डवः निटिलस्त्रितकरमाम्बु सम्भूतज्ज्वलितताननः वज्रसिंहो महमूर्ति भीमो भीमपराक्रमः स्वभक्तार्पितकारुण्यो बहुक्तो बहुरूपधृक् एवम् अष्टोत्तरशतं नाम्ना नरसिंहरूपिणः नरकेसरिणा दत्तं स्वप्ने शेषाय धीमते आयुरारोग्यसम्पत्तिः पुत्रपौत्रप्रवर्धन। ॐ श्री नरसिंहः पुष्कराक्षः करालविकृताननः हिरण्यकशिपोर्वक्षो विदारणनखाङ्कुशः प्रह्लादवरदः श्रीमान् न प्रमेयः पराक्रमः अभक्तजनसंहारी भक्तानामभयप्रदः ज्वालामुखस्तीक्ष्णकेश तीक्ष्णदष्ट्रो भयङ्करः उत्तप्तहेमसङ्काश सटाधूतबलाहकः त्रिनेत्रकपिलः प्रांशु सोमसूर्याग्निलोचनः स्थूलग्रीवः प्रसन्नात्मा जाम्बूनदपरिधृतः व्योमकेशः प्रभृतिभिस्त्रिदेवेशैरविष्टुतः उपसंहृत्सप्तार्चिः कवलीकृतमारुतः दिग्गजावलिदर्पघ्नः कद्रोजविषनाशनः अभिचारक्रियाहन्ता ब्रह्मण्यो भक्तवत्सलः समुद्रसलिलतात्राता हलाहलविशीर्णकृत ओजः प्रपूरिताशेष चलाचलजगत्त्रयः ऋषिकेशो जगत्त्राणः सर्वगः सर्वकामदः नास्तिकप्रत्ययथार्थाय दर्शितात्मा प्रभाववान् हिरण्यकशिरोपग्रे सभास्तम्भसमुद्भवः उग्राग्निज्वालमाली च श्रुतीक्ष्णो भीमदर्शनः दग्धाखिलजगज्जन्तु कारणं जगतामपि आधारः सर्वभूतानाम् ईश्वरः सर्वटाटकः विष्णुर्जिष्णुर्जगतधाम बहिरन्तः प्रकाशकः योगिहृत्पद्ममध्यस्थो योगो योगविदुत्तमः स्रष्टा हरता जगत्त्राता व्योमरूपी जनार्दनः चिन्मयः प्रकृतिः साक्षी गुणातीतो गुणाश्रयः मखविच्छेदकृत्कर्ता सर्वपाशविदारकः व्यक्ताव्यक्तः स्वरूपो यः सूक्ष्म सदसदात्मकः अव्ययः शाश्वतोऽनन्तो वीरजित्परमेश्वरः मायावी मरुदाधारो निमिषोऽक्षर एव च अनादिनिधनो नित्यः प्रब्रह्माभिदायकः शङ्खचक्रगदाशार्ङ्ग प्रकाशित चतुर्भुजः पीताम्बरधरः स्रग्वी कौस्तुभाभरणोज्ज्वलः श्रियाद्भासितवामाङ्ग श्रीवत्सेन विराजितः प्रसन्नवदनः शान्तो लक्ष्मीप्रियपरिग्रहः वासुदेवो महादेवो वाक्यपुष्पप्रभूचितः उद्युक्ताहवहुङ्कार भीषिताखिलदिङ्मुखः गर्जन्वीरासनासीनः कठोरकुटिलेक्षणः दैतेयक्षतवोक्षस्त्री गार्द्रीकृतनखायुधः अशेषप्राणिभयदः प्रचण्डो दण्डताण्डवः निटिलस्त्रितकरमाम्बु सम्भूतज्ज्वलितताननः वज्रसिंहो महमूर्ति भीमो भीमपराक्रमः स्वभक्तार्पितकारुण्यो बहुक्तो बहुरूपधृक् एवम् अष्टोत्तरशतं नाम्ना नरसिंहरूपिणः नरकेसरिणा दत्तं स्वप्ने शेषाय धीमते आयुरारोग्यसम्पत्तिः
पुत्रपौत्र प्रवर्धन। ओम श्री नृसिंह पुष्कराक्षः कराल विकृताननः हिरण्यकशिपोर्वक्षो विदारण नखांकुशः प्रह्लाद वरदः श्रीमान् न प्रमेय पराक्रमः अभक्त जन संहारी भक्तानाम भयप्रदः ज्वालामुखस्तीक्ष्ण केश तीक्ष्ण दष्ट्रो भयंकरः उत्तप्त हेम संकाश सटाधूत बलाहकः त्रिनेत्र कपिलः प्रांशु सोम सूर्याग्निलोचनः स्थूलग्रीवः प्रसन्नात्मा जाम्बूनद परिधृतः व्योमकेशः प्रभृतिभिः त्रिदेवेशैरविष्टुतः उपसंहृत सप्तार्चिः कवलीकृतमारुतः दिग्गजावलिदर्पघ्नः कद्रोज विषनाशनः अभिचारक्रियाहन्ता ब्रह्मण्यो भक्तवत्सलः समुद्रसलिलतात्राता हलाहल विशीर्णकृत ओजः प्रपूरिताशेष चलाचल जगत्त्रयः ऋषिकेशो जगत्त्राणः सर्वगः सर्वकामदः नास्तिक प्रत्ययथार्थाय दर्शितात्मा प्रभाववान् हिरण्यकशिरोपग्रे सभास्तंभ समुद्भवः उग्राग्निज्वालमाली च श्रुतीक्ष्णो भीमदर्शनः दग्धाखिल जगज्जन्तु कारणं जगतामपि आधारः सर्वभूतानां ईश्वरः सर्वटाटकः विष्णुर्जिष्णुर्जगतधाम बहिरन्तः प्रकाशकः योगिहृत्पद्ममध्यस्थो योगो योगविदुत्तमः स्रष्टा हरता जगत्त्राता व्योमरूपी जनार्दनः चिन्मयः प्रकृतिः साक्षी गुणातीतो गुणाश्रयः मखविच्छेदकृत्कर्ता सर्वपाशविदारकः व्यक्ताव्यक्तः स्वरूपो यः सूक्ष्म सदसदात्मकः अव्ययः शाश्वतोऽनन्तो वीरजित् परमेश्वरः मायावी मरुदाधारो निमिषोऽक्षर एव च अनादिनिधनो नित्यः प्रब्रह्माभिदायकः शङ्खचक्रगदाशार्ङ्ग प्रकाशित चतुर्भुजः पीताम्बरधरः स्रग्वी कौस्तुभाभरणोज्ज्वलः श्रियाद्भासित वामाङ्ग श्रीवत्सेन विराजितः प्रसन्नवदनः शान्तो लक्ष्मीप्रियपरिग्रहः वासुदेवो महादेवो वाक्यपुष्पप्रभूचितः उद्युक्ताहवहुङ्कार भीषिताखिलदिङ्मुखः गर्जन्वीरासनासीनः कठोरकुटिलेक्षणः दैतेयक्षतवोक्षस्त्री गार्द्रीकृतनखायुधः अशेषप्राणिभयदः प्रचण्डो दण्डताण्डवः निटिलस्त्रितकरमाम्बु सम्भूतज्ज्वलितताननः वज्रसिंहो महमूर्ति भीमो भीमपराक्रमः स्वभक्तार्पितकारुण्यो बहुक्तो बहुरूपधृक् एवं अष्टोत्तरशतं नाम्ना नरसिंहरूपिणः नरकेसरिणा दत्तं स्वप्ने शेषाय धीमते आयुरारोग्य संपत्तिः पुत्रपौत्र प्रवर्धन। ओम श्री नृसिंह पुष्कराक्षः कराल विकृताननः हिरण्यकशिपोर्वक्षो विदारण नखांकुशः प्रह्लाद वरदः श्रीमान् न प्रमेय पराक्रमः अभक्त जन संहारी भक्तानाम भयप्रदः ज्वालामुखस्तीक्ष्ण केश तीक्ष्ण दष्ट्रो भयंकरः उत्तप्त हेम संकाश सटाधूत बलाहकः त्रिनेत्र कपिलः प्रांशु सोम सूर्याग्निलोचनः स्थूलग्रीवः प्रसन्नात्मा जाम्बूनद परिधृतः व्योमकेशः प्रभृतिभिः त्रिदेवेशैरविष्टुतः उपसंहृत सप्तार्चिः कवलीकृतमारुतः दिग्गजावलिदर्पघ्नः कद्रोज विषनाशनः अभिचारक्रियाहन्ता ब्रह्मण्यो भक्तवत्सलः समुद्रसलिलतात्राता
हलाहल विशीर्ण कृत ओजः प्रपूरिताशेष चलाचल जगत्त्रयः ऋषिकेशो जगत्त्राणः सर्वगः सर्वकामदः नास्तिक प्रत्ययथार्थाय दर्शितात्मा प्रभाववान् हिरण्यकशिरोपग्रे सभास्तंभ समुद्भवः उग्राग्निज्वालमाली च श्रुतीक्ष्णो भीमदर्शनः दग्धाखिल जगज्जन्तु कारणं जगतामपि आधारः सर्वभूतानां ईश्वरः सर्वटाटकः विष्णुर्जिष्णुर्जगतधाम बहिरन्तः प्रकाशकः योगिहृत्पद्ममध्यस्थो योगो योगविदुत्तमः स्रष्टा हरता जगत्त्राता व्योमरूपी जनार्दनः चिन्मयः प्रकृतिः साक्षी गुणातीतो गुणाश्रयः मखविच्छेदकृत्कर्ता सर्वपाशविदारकः व्यक्ताव्यक्तः स्वरूपो यः सूक्ष्म सदसदात्मकः अव्ययः शाश्वतोऽनन्तो वीरजित् परमेश्वरः मायावी मरुदाधारो निमिषोऽक्षर एव च अनादिनिधनो नित्यः प्रब्रह्माभिदायकः शङ्खचक्रगदाशार्ङ्ग प्रकाशित चतुर्भुजः पीताम्बरधरः स्रग्वी कौस्तुभाभरणोज्ज्वलः श्रियाद्भासितवामाङ्ग श्रीवत्सेन विराजितः प्रसन्नवदनः शान्तो लक्ष्मीप्रियपरिग्रहः वासुदेवो महादेवो वाक्यपुष्पप्रभूचितः उद्युक्ताहवहुङ्कार भीषिताखिलदिङ्मुखः गर्जन्वीरासनासीनः कठोरकुटिलेक्षणः दैतेयक्षतवोक्षस्त्री गार्द्रीकृतनखायुधः अशेषप्राणिभयदः प्रचण्डो दण्डताण्डवः निटिलस्त्रितकरमाम्बु सम्भूतज्ज्वलितताननः वज्रसिंहो महमूर्ति भीमो भीमपराक्रमः स्वभक्तार्पितकारुण्यो बहुक्तो बहुरूपधृक् एवम् अष्टोत्तरशतं नाम्ना नरसिंहरूपिणः नरकेसरिणा दत्तं स्वप्ने शेषाय धीमते आयुरारोग्यसम्पत्तिः पुत्रपौत्रप्रवर्धन।